राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराजसुधापायी राकातिथ्यभिलाषकाः कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तुदाः सैंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराजसुधापायी राकातिथ्यभिलाषकाः कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तुदाः सैंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराजसुधापायी राकातिथ्यभिलाषकाः कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तुदाः सैंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायः सदा क्रोधी
चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराजसुधापायी राकातिथ्यविलाशकाः कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तुदाः सैंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायाः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराजसुधापायी राकातिथ्यविलाशकाः कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तुदाः सैंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायाः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराजसुधापायी राकातिथ्यविलाशकाः कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तुदाः सैंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायाः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः
ग्रहराज सुधापायी राकातिथ्यविलासकाः कालदृष्टेः कालरूपाः श्रीकण्ठ हृदयाश्रयाः विदिन्तु दाहसंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराज सुधापायी राकातिथ्यविलासकाः कालदृष्टेः कालरूपाः श्रीकण्ठ हृदयाश्रयाः विदिन्तु दाहसंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराज सुधापायी राकातिथ्यविलासकाः कालदृष्टेः कालरूपाः श्रीकण्ठ हृदयाश्रयाः विदिन्तु दाहसंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराज सुधापायी राकातिथ्यविलासकाः
कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तु दाहसंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः राहुर्दानवमन्त्रे च सिंहिका चित्तनन्दनाः अर्धकायाः सदा क्रोधी चन्द्रादित्यविमर्दनाः रौद्रो रुद्रप्रियो दैत्याः स्वर्भानुर्भानुभीतिदाः ग्रहराजसुधापायी राकातिथ्यभिलाषकाः कालदृष्टेः कालरूपाः श्रीकण्ठहृदयाश्रयाः विदिन्तु दाहसंहिकेयो घोररूपो महाबलाः ग्रहपीडाकरोदस्ते रक्तनेत्रो महोदराः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नराः या पठेन्महते पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलाश्रियं धान्यं पशूंस्तथा ददाति राहुस्तस्मै य पठे स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेद्वर्षशतं नराः।